तथा सुषेव एधिनः शुभगुं शुभं स्वस्त्यजनन्तारिक्षमरिष्टनेमिर्महद्भूतम्बानसं देवतानाम् असुरघ्नमिन्द्रशकं समत्सुबृहद्य सोनामनुवारहेमा भगवहोमजमाङ्गलसङ्गजं स्वस्त्यात्रेजं मनसादिदाक्षं प्रयतवानिशरणं प्रपद्ये स्वस्ति सम्बाधे शुभयन्नोऽस्तु शुभगुं शुभं शुभगुं शुभम् ओम माधवाय स्वाहा केशवाय नमः नारायणाय नमः माधवाय नमः गोविंदा विष्णुमधुसूदनाथ विक्रमा वामना श्रीधरा ऋषिकेश पद्मनाभ दामोदराय नमः शंकरधरा वासुदेवा परिषद दक्षिणां गृहीत्वा आत्मप्रत्यक्षं कृत्वा ओम समस्त संवत्समवाप्ति हेतवः समुद्धितापत्कुलधूमकेतवः अपार संसार समुद्रसेतवः पुनन्तु मां ब्राह्मणपादपांसवः आपद्घनध्वान्तसहस्रभानवः समीहितार्थार्पण कामधेनवः समस्ततीर्थाम्बुपवित्रमूर्तजो रक्षन्तु मां ब्राह्मणपादपांसवः आदिव्याधिहन्त्रूणां मृत्युदारिद्र्यजनाशनं श्रीपुष्टिकीर्तितं वन्दे विप्रश्रीपादपङ्कजं विप्रौखदर्शनात् सद्यः धीयन्ते मापरासजः वन्दनात् मङ्गलावाप्तिर्जनादस्युतं पदम् यावती वै देवतास्ताः सर्वा वेदविधिब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यो द्विवेदिवे नमस्कुरुजाम्ना श्रीलङ्कीर्तते देता एव देवताः प्रीणाति इद्धरु చెప్పండి अशेषे हे परिषदु मदीयां विज्ञापनां अवधार्य मया समर्पितां इमां परिषदु दक्षिणां यथोक्त दक्षिणां इव स्वीकृत्य वीरपुर చెప్పండి मम अस्य कुमारस्य जन्म अभ्यासात् जन्म प्रभृति मध्ये चौल उपनयन पर्यन्तं अस्य कुमारस्य जन्म अभ्यासात् जन्म प्रभृति मध्ये चौल उपनयन पर्यन्तं मातृ स्तन्यपान निष्ठनु मूत्र पर्युषित अन्नभोजन इద్దరు కరిపడుతున్నారండి అనుసంధానం